बोलिए गणपति महाराज की जय, गणेश भगवान की जय, सकल गुण निधान की जय। प्रिय भक्तों, वैसे तो गणेश जी महाराज के सभी रूप बहुत सुंदर हैं, लेकिन गजमुख जो गणेश हैं ये बड़ा ही आनंददायक है, बहुत सुख प्राप्त कराता है। इसका ध्यान और स्मरण मनुष्य को अंदर तक चिर शांति प्राप्त कराता है। किसी प्रकार की मन में चिंता हो तो आप इसका ध्यान करेंगे तो असीम शांति प्राप्त होगी। हम एक ऐसा मंत्र लेकर आए हैं भक्तों कि अगर आप ध्यान नहीं कर पा रहे हैं, विवशता है, घर में ऑफिस में कलह है, अशांति है, तो मात्र आप हमारे द्वारा बताए जा रहे इस मंत्र को 21 बार चलाकर छोड़ दीजिएगा। एक बार चलाकर छोड़ेंगे तो 21 बार तक ये आपको सुनने को मिलेगा। अगर थोड़ा सा भी ध्यान आपने इधर कर दिया और 21 बार श्रवण कर लिया तो वही आनंद आपको प्राप्त होगा, वही चिर शांति आपको ईश्वर देंगे। गणपति भगवान आपके मन में अपार शांति प्रदान करेंगे। कौन सा मंत्र है, कौन से ऐसे गजमुख का चिंतामणि मंत्र है जो आपकी चिंताओं को दूर करता है, आइए बताते हैं। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति। योगीन्द्रैर्ब्रह्मरुद्रैः सकल गुणमयं श्री हरेन्द्रेण संगम गम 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति।
योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति
योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति
योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति
योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति
योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति
योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति योगीन्द्रैर्ब्रह्मरुद्रैः सकलगुणमयं श्रीहरेन्द्रेण सङ्गम् गं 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 गणेशं गजमुखं भितो व्यापकं चिन्तयति